नमस्ते मित्राणि शुभसन्ध्या। सीटेड 20-21 ये विद्यार्थिनः सन्ति तेषां कृते अद्य वयं प्रत्ययसन्दर्भात् एकं व्याकरणभागम् आनीतवन्तः। वयं प्रत्ययसन्दर्भे चर्चां कुर्मः। पुनश्च परीक्षोपयोगी केचन प्रश्नाः अपि सन्ति, प्रत्ययसम्बन्धीयप्रश्नाः, तेषां विषये अपि चर्चां कुर्मः। ये प्रथमवारम् एतत् पश्यन्ति ते सब्स्क्रैब् कुर्वन्तु। पुनश्च अन्यमित्रैः साकमपि भवन्तः एतत् लिङ्क् शेर् कुर्वन्तु, येन सर्वे अपि लाभान्विताः भवितुम् अर्हन्ति। इदानीं सामान्यरूपेण जानीमः प्रत्यय इत्युक्ते किम्। प्रत्यय अर्थात् प्रतीयते विधीयते इति प्रत्ययः, अर्थात् धातोः पुनश्च प्रातिपादिकात् च परं यः युज्यते सः प्रत्यय इति कथ्यते। अर्थात् धातु जानीमः वयं, क्रियापदानां मूलं भवति धातु, धातुः परं पुनश्च प्रातिपादिकम् अर्थात् शब्दस्य मुख्यं भागः भवति प्रातिपादिकम्। एतयोः अनन्तरं यस्य योजनं भूत्वा कश्चन नूतनपदस्य निर्माणं भवति तदेव प्रत्ययः इति उच्यते। पुनश्च प्रत्यये अपि पञ्चविधः, यथा विभक्ति, अग्रे अस्ति कृत्, विभक्ति कृत्, पुनः तद्धितः, स्त्रीप्रत्ययः, अग्रे अस्ति धात्वावयवः इति। विभक्ति अर्थात् सामान्यरूपेण पश्यन्तु, प्रथमविभक्ति मध्ये किं भवति, सु औजस् एते सर्वे भवन्ति। तथैव कृत् अर्थात् धातोः परं यस्य योजनं भवति तदेव कृत् प्रत्ययान्तशब्दः भवन्ति, कृदन्त इति अपि वयं वदामः। तथैव तद्धित, तद्धित भवति शब्दस्य अनन्तरं भवति यस्य योजनं। पुनश्च स्त्रीप्रत्यय, स्त्रीप्रत्यय इत्युक्ते पुल्लिङ्गशब्दस्य स्त्रीलिङ्गे परिवर्तनम् एव स्त्रीप्रत्यय इति उच्यते। अत्र स्त्रीप्रत्यय सामान्यरूपेण टाप्, पुनश्च गीप् गीस् एते सर्वे सन्ति। पुनश्च कृत् प्रत्यये ता तबतु शत्रुषा नच् एते सर्वे सन्ति। अग्रे अपि वयम् एतेषाम् अभ्यासमपि कुर्मः। अत्र अहं सामान्यरूपेण प्रत्ययसन्दर्भे उक्तवान्। अद्य वयम् अधिकाधिक कृत् प्रत्ययसम्बन्धीयप्रश्नान् एव चर्चां कुर्मः। कृत् प्रत्ययान्त पश्यन्तु, ये भवन्ति धातोः परं व्यवहारं भवन्ति ते एव कृत् प्रत्यय इति उच्यते। सामान्यरूपेण कृत् प्रत्ययान्तशब्दानामपि यदा प्रत्ययस्य योजनं भवति तदा किं भवति, तेषां गुणं भवति, पुनश्च वृद्धिः भवति। यथा सामान्यरूपेण पश्यन्तु, यदि एकः प्रत्ययः अस्ति, तुमुन् प्रत्ययः भवतु अथवा तुमुन् प्रत्ययः भवतु अथवा ल्यूट् प्रत्ययः भवतु, एतेषां प्रत्ययानां यदा योजनं धातुः सह भवति तदा किं भवति, एतेषां गुण अथवा वृद्धिः भवति। उदाहरणम् अत्र एकं स्थापयामि। गुण अथवा वृद्धेः एकम् उदाहरणं। गुण अर्थात् यथा ईयकार अस्ति, एकं क्षणं, अत्र सम्यक् रूपेण मार्जयामः। इ अस्ति चेत् तत्र किं भवति, इ आगच्छति, पुनरेकवारं, यदि इ अस्ति तर्हि ईयतेस्य ए कुत्रचित् भवति, सर्वत्र इति न, कुत्रचित् भवति। ऋकार अस्ति चेत् अर् इति आदेशः भवति। तथैव एवं प्रकारेण उ अस्ति चेत् अव आदेशः भवति। एवं प्रकारेण सामान्यरूपेण परिवर्तनं भवति। यथा लिखति इति अस्ति, लिख् धातुः अस्ति, तत्र किं भवति, लिख् इति अस्ति चेत् तत्र लेखितुम् इति भवति। लिख् अस्ति चेत् किं भवति, लेख् इति भवति। अस्तु, एतत् किञ्चित् सामान्यरूपेण भवन्तः अवगच्छन्तु। अग्रे एतस्मिन् विषये विस्तृतरूपेण अस्माकं चर्चा भविष्यति। प्रथमप्रश्नः अस्ति, पश्यन्तु। भुज् धातोः तुमुन् प्रत्ययान्तशब्दः वर्तते। भुज् धातुः अस्ति, भुज् धातुः तुमुन् प्रत्ययान्तशब्दः कः अस्ति। अत्र विकल्पाः सन्ति, भुजुतुं, भोजुतुं, भक्तुं, भुक्तुं। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु एव। सम्यक् उत्तरं किम् अस्ति, भुजुतं वा भोजुतुं वा भोक्तुं वा भुक्तुम्। अत्र सम्यक् उत्तरं भवति भोक्तुम् इति। अत्र भुज् अस्ति, पूर्वमेव उक्तवान्, गुणः भवति, वृद्धिः भवति कुत्रचित्। अत्र उकारस्य किम् अभवत्, ओकारः अभवत्। भुजुतुं, भुज् धातुः तुमुन् प्रत्यये भोक्तुम् इति भवति। भुजतुं वा भोजुतुं न भवति, भोक्तुम् इति भवति। अग्रे पुनः अग्रिमं प्रश्नं प्रति गच्छामः। यदि भवन्तः जस्य इति स्थाने कथं क इति आदेशः भवति, जस्त् स्थाने क इति पदस्य कथम् आदेशः भवति इत्युक्ते व्यञ्जनसन्धि अनुगुणम् एतत् परिवर्तनम् अभवत्। व्यञ्जनसन्धिसन्दर्भे अहम् एकं स्वतन्त्रं वीडियों कृतवान्, तदपि गत्वा भवन्तः द्रष्टुम् अर्हन्ति। अत्र सम्यक् उत्तरं भवति भोक्तुम् इति। अग्रिमं प्रश्नं प्रति गच्छामः। बन्धुतापदे प्रत्ययः अस्ति। बन्धुता इति पदम् अस्ति, अत्र प्रत्ययः किम् अस्ति। पश्यन्तु, बन्धुता इति पदं किम् अस्ति प्रारम्भिकसमये, एतद्
कृत् प्रत्ययान्त न भविष्यति, यतोहि अत्र एतत् किम् अस्ति, शब्दयुक्तम् अस्ति। धातु भवति चेत् तत्र किं भवति, कृदन्त भवति, अतः एतत् तद्धित भवति। अतः अत्र सम्यक् उत्तरं किं भवति, भवन्तः अपि वक्तुम् अर्हन्ति। तरप् तमप् तृच् तल्, अत्र चत्वारि विकल्पाः सन्ति, ये जानन्ति उत्तरं वदन्तु। अत्र सम्यक् उत्तरं भवति तल् प्रत्ययः इति। अर्थात् पश्यन्तु, तरप् तमप् पश्यन्तु, तरप् पुनश्च तमप्, तर इति तरप् इति प्रत्ययस्य अन्तिमवर्ण किं भवति, अन्ते आगच्छति तरः इति पदः एव आगच्छति। यथा तुम् इत्यस्य तुम् आगच्छति, तथैव तर इति पदस्य प्रत्ययस्य तरः इति आगच्छति। तथैव तमप् इति प्रत्ययस्य आगच्छति तम् इति। अतः एतद्द्वयं तु न भवति एव, किन्तु तल् इति प्रत्ययस्य किं भवति, त इति केवलम् आगच्छति। तल् इति प्रत्ययस्य तल् आगच्छति। तत्रापि पुनः जातिवाचक भाववाचके किं भवति, तल् प्रत्ययस्य अन्ते किं भवति, त इति भवति केवलं। क्षणमेकं, तरप् इति तल् इति प्रत्ययस्य अन्ते भवति त इति। अतः बन्धु प्लस् त बन्धुत इति भवति, भाववाचके बन्धुता इति आगच्छति। अतः सम्यक् उत्तरं भवति ऑप्शन डी तल् इति। अग्रे अस्ति तृतीयप्रश्नः, नाटकपदे प्रत्ययः अस्ति, नाटकः एकं पदम् अस्ति, तत्र कः प्रत्ययः अस्ति, घञ् अण्यत् अणिनि अणु, भवन्तः उत्तरं वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं किं भवति, अत्र सम्यक् उत्तरं भवति ऑप्शन डी एव भवति, अणु इति। नाटक अत्र अणु इति प्रत्यये आगच्छति, अन्तिमवर्णः अक इति आदेशः भवति। नाटक प्लस् अक नाट् प्लस् अक नाटकः इति पदं सिद्धं भवति एव। अग्रे पश्यामः, निम्नलिखितेषु यत् प्रत्ययान्तशब्दः वर्तते, अधो ये पदाः सन्ति तेषु यत् प्रत्ययान्तपदः कः अस्ति। चत्वारि विकल्पाः सन्ति, चय्यः, भृत्यः, आदृत्यः, पुनश्च अग्रे अस्ति मृज्यः इति। चय्यः, भृत्यः, आदृत्यः, मृज्यः इति चत्वारि विकल्पाः सन्ति। अत्र सम्यक् उत्तरं किं भवन्ति, भवन्तः अपि तत्र कमेण्ट् मध्ये वक्तुम् अर्हन्ति एव। निम्नलिखितेषु यत् प्रत्ययान्तशब्दः वर्तते, अत्र सम्यक् उत्तरं भवति चय्यः इति यत् प्रत्ययान्तशब्दः अस्ति, यतोहि अन्ये त्रयः ये सन्ति ते किं भवन्ति, क्यप् प्रत्ययान्तशब्दः अस्ति। यथा क्यप् प्रत्ययान्त केचन शब्दानाम् अपि अहम् अत्र उपस्थापनं करोमि, यथा इत्यः, कृत्यः, आदृत्यः, कृत्यः, शिष्यः, स्तुत्यः, एते सर्वे भवन्ति कृत् प्रत्ययान्त क्यप् प्रत्ययान्तशब्दः। यत् प्रत्ययस्य अपि अन्ते य आगच्छति, कृत् प्रत्ययस्य क्यप् प्रत्ययस्य अन्ते अपि य एव आगच्छति, किन्तु एते केचन निर्दिष्टाः सन्ति, यत्य, कृत्य, आदृत्य, शिष्य, स्तुत्य, एते सर्वे क्यप् प्रत्ययान्तशब्दाः भवन्ति। अतः सम्यक् उत्तरम् अत्र भवति चय्यः इति। अग्रे गच्छामः, धृत्वा इत्यत्र कः प्रत्ययः प्रयुक्तः अस्ति, अत्यन्तः सरलः प्रश्नः अस्ति एव। त सानच् तबतु त्वा, त प्रत्ययस्य अन्ते आगच्छति त, सानच् प्रत्ययस्य अन्ते आगच्छति मान अथवा आन आगच्छति, अतः एतदपि न भवति, आन अथवा मान आगच्छति। तबुर् प्रत्ययस्य अन्ते तवत् इति प्रत्ययः आगच्छति, तथैव त्वा इति प्रत्ययस्य अन्ते आगच्छति त्वा इति। अतः सम्यक् उत्तरम् अत्र किं भवति, अन्तिममेव त्वा प्रत्ययः एव भवति। त्वा धृत्वा धातु मध्ये त्वा प्रत्ययः एव अस्ति। शत्रुप्रत्ययान्ते शब्दे प्रत्ययस्य अवशिष्यते, यत् शत्रुप्रत्ययः अस्ति तस्य अन्ते किम् अवशेषं भवति, अवशिष्टं भवति। अत्र पश्यन्तु, चत्वारि विकल्पाः सन्ति, आन्, आत्, आन्, मान्। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् लिखन्तु एव। सामान्यरूपेण किञ्चित् क्लिष्टः प्रश्नः अपि वर्तते, आन्, आत्, आन्, मान्। अत्र सम्यक् उत्तरं भवति आत् इति, यतोहि आन् इति तु नास्ति एव, ल्युट् प्रत्ययः आगच्छति आन्, आन्न मान एतत् शब्दद्वयं भवति सानच् प्रत्यये। कथं भवति एकवारं सामान्यरूपेण अपि अहम् अत्र प्रदर्शयामि। यथा शत्रुप्रत्ययः अस्ति, शत्रुप्रत्ययः पश्यन्तु, एतद् भवति शत्रुप्रत्ययः, एतस्य अन्ते किम् अस्ति, स प्लस् अत् प्लस् रु, श धातु, क्षम्यतां सवर्णः प्लस् अत् अन्ते रु, ऋकारस्य लोपः भवति, स इत्यस्यपि लोपः भवति, केवलम् अत् इति पदस्य एव अत्र प्रयोगं भवति। अत्र सम्यक् उत्तरं भवति शत्रुः इति प्रत्ययस्य अन्ते भवति अत् इति वर्णः एव। अग्रे पश्यामः, लभ्यम् इति पदे प्रकृतिप्रत्ययौ स्त
एकं पदमस्ति लभ्यमिति। लभ्यमिति पदे प्रकृति एवं पुनश्च प्रत्ययः कः भवति? विकल्पः लभयुक्त यत्, लभयुक्त ण्यत्, लभयुक्त क्यप्, लभयुक्त ल्यप्। सम्यक् उत्तरं तु भवन्तः वक्तुम् अर्हन्ति एव। लभयुक्त ल्यप् तु न भवति, यतोहि ल्यप् प्रत्ययस्य प्रयोगः उपसर्गात् पूर्वं भवति, अतः ल्यप् प्रत्ययः अत्र सिद्धं न भवति, सम्यक् न भवति। अन्ये सन्ति यत् ण्यत् क्यप्, सर्वेषाम् अन्ते अपि ल्यप् प्रत्ययस्य अन्ते अपि सर्वेषाम् अन्ते यकार एव आगच्छति एव, ल्यप् प्रत्ययः न भवति, यतोहि ल्यप् प्रत्ययस्य प्रयोगः उपसर्गात् पूर्वं भवति। अतः अन्यं किं भवितुम् अर्हति भवन्तः अपि वक्तुम् अर्हन्ति एव। अत्रापि इतोपि एकं विषयं वयं सामान्यरूपेण जानीमः। ण्यत् प्रत्ययः पुनश्च क्यप् प्रत्ययः पुनश्च यत् प्रत्ययः, एतेषां प्रयोगः कथं भवति सामान्यरूपेण पश्यन्तु। हलन्तवर्णः यदि अस्ति अर्थात् व्यञ्जनवर्णः अस्ति चेत् तत्र किं भवति? ण्यत् प्रत्ययः भवति। अन्ते यदि हलन्त व्यञ्जनवर्णः अस्ति तर्हि तत्र किं भवति? ण्यत् प्रत्ययः भवति। किन्तु यदि स्वरवर्णः अस्ति तर्हि तत्र यत् प्रत्ययस्य व्यवहारं भवति। यथा पा, गा, गा तु नास्ति, गै, एतत् सर्वं भवति किम्? अन्ते किम् अस्ति? एतेषां स्वरवर्णः अस्ति, अतः तत्र यत् प्रत्ययः भवति। किन्तु अन्यत्र सर्वत्र ण्यत् प्रत्ययः भवति। अत्र सम्यक् उत्तरम् अतः किं भवितुम् अर्हति? ण्यत् प्रत्ययः। किन्तु सम्यक् उत्तरं भवति यत् प्रत्ययः। लब् युक्त यत्, लभ्यत्, लभ्यम् इति भवति। यथा लाभ, सस्, गम्, एतत् सर्वं भवति परिवर्तनं सामान्य व्यतिक्रमरूपेण एव एते सर्वे व्यवहारं भवन्ति एव। सम्यक् उत्तरमस्ति लाभ प्लस् यत्, लभ्यम् इति। अग्रे गच्छामः, पश्यामः। दृश् धातुः तुमुन् प्रत्यययोगेन शब्दः निष्पद्यन्ते। दृश् धातुः तुमुन् प्रत्ययस्य योगे कः शब्दः भवति? द्रष्टुं, दर्शयितुं, दृष्टुं, दर्शितुं। तुमुन् प्रत्ययान्त शब्दः अस्ति। किं सम्यक् भवितुम् अर्हन्ति भवन्तः वक्तुम् अर्हन्ति एव? हाँ, वदन्तु एव किं सम्यक् भवितुम् अर्हन्ति? दृश् धातुः तुमुन् प्रत्यययोगेन द्रष्टुम् इति सम्यक् भवति। दृश् धातुः तुमुन् प्रत्यययोगेन द्रष्टुम् इति सम्यक् उत्तरं भवति। अग्रिमः प्रश्नः, छिद्युक्तता प्रत्ययः सम्यक् किं भवति? छिद्युक्तता छिन्नः, छिद्रः, छिद्रक्तः, छित्तः इति चत्वारः विकल्पाः सन्ति। सम्यक् उत्तरं भवन्तः वक्तुम् अर्हन्ति। छिद् प्लस् त छिन्नः इति सम्यक् भवति। छिद् प्लस् त छिन्नः। तथैव अन्ये अपि भवितुम् अर्हन्ति। भीद्युक्तता भिन्नः, खीद्युक्तः खिन्नः, एवं प्रकारेण अपि परिवर्तनं भवन्ति। यदि पदान्ते दकार भवति तस्य परिवर्तनं नकार एव भवति। यथा छिद्दः छिन्नः, भिद्दः भिन्नः, खीदः खिन्नः, एवं प्रकारेण सामान्य परिवर्तनं भवति। अग्रिमः प्रश्नः, शानच् प्रत्ययात् सन्दर्भे अस्ति एव। शानच् प्रत्ययस्य भवति, शानच् प्रत्ययस्य व्यवहारः भवति वर्तमानकालार्थे, भूतकालार्थे, भविष्यत्कालार्थे, अद्यतनभूतकालार्थे। अत्यन्तं सरलः प्रश्नः एव अस्ति। शानच् प्रत्ययस्य व्यवहारः भवति वर्तमानकालार्थे। भवन्तः शत्रुशानच् एतत् पदद्वयं प्रत्ययद्वयं सर्वदा वर्तमानकालार्थे व्यवहारं भवति। यथा बालकः खेलन् अपतत्, बालकः क्रीडन् अपतत्, अहम् अपश्यन्, एवं प्रकारेण सामान्यरूपेण परिवर्तनं भवति, व्यवहारं भवति। शानच् प्रत्ययस्य व्यवहारः वर्तमानकालार्थे एव भवति। भूतकालार्थे तवत् प्रत्ययस्य व्यवहारः भवति, तथैव भविष्यत्कालार्थे भवति तव्य अन्य प्रत्ययस्य व्यवहारः। अतः सम्यक् उत्तरम् अत्र भवति वर्तमानकालार्थे इति। अग्रिमं प्रश्नं प्रति गच्छामः। 11ात्मकः प्रश्नः, बुद्धिमान् इत्यत्र कः प्रत्ययः? बुद्धिमान् इति पदमस्ति, तत्र कः प्रत्ययः भवति? मतुप्, तवतु, तुमुन्, त। एतद् शब्दस्य अन्ते व्यवहारः भवति, अतः सामान्यरूपेण भवन्तः अपि अवगच्छन्ति इति चिन्तयामि। तवत् प्रत्ययः तु न भवति, तवत् प्रत्ययः कृदन्त अस्ति, धातुः परं भवति। तथैव तुमुन् अपि धातुः परं भवति, त अपि तथैव धातुः परमेव भवति। अतः एतत् त्रयं न भवति, अतः सम्यक् उत्तरं भवति। अत्र मतुप्रत्ययः भवति। मतुप्रत्ययस्य अन्ते आगच्छति मत् इति। बुद्धिमान् प्लस् मत् बुद्धिमत् भवति। तस्य पुल्लिङ्गे बुद्धिमान्, स्त्रीलिङ्गे बुद्धिमती इति सिद्धं भवति। यथा श्रीमान्, श्रीमती, एवं प्रकारेण भवति, तथैव बुद्धिमान् अपि भवति। मतुप्रत्ययः अन्ते आगच्छति किं? मत्। पुनरेकवारं स्पष्टतां करोमि। मत्, तदनन्तरं पुनस्य मत् इति वर्णस्य प्रयोगः बुद्धिमत् इति भवति। अनन्तरं पुल्लिङ्गे बुद्धिमान् इति सिद्धं भवति। पुनश्च स्त्रीलिङ्गे बुद्धिमती इति सिद्धं भवति। अन्ये अपि शब्दाः तथैव सन्ति एव।
शयनं पदे प्रकृतिप्रत्ययौ स्त। शयनम् इति एकं पदम् अस्ति, तत्र प्रकृति पुनश्च प्रत्ययं किम् अस्ति? शै प्लस् अच्, सि प्लस् णिनि, सौ प्लस् इन्। सम्यक् उत्तरं किं भवन्तः वक्तुम् अर्हन्ति? सिङ् प्लस् ल्यूट्। सम्यक् उत्तरं किं भवन्तः अपि वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति सिङ् प्लस् ल्यूट् शयनम् इति सिद्धं भवति। ल्यूट् प्रत्ययान्तः सर्वदा नपुंसकलिङ्गे भवति। ल्यूट् प्रत्ययस्य अन्ते आगच्छति अन् इति। ल्यूट् प्रत्ययस्य अन्ते आगच्छति अन्। अत्र सिङ् प्लस् अन् शयन् इति भवति। तत्र ल्यूट् प्रत्यय यतो हि नपुंसकलिङ्गवते भवति, अतः शयनम् इति शब्दम् अन्ते निष्पन्नः भवति। अग्रिमं प्रश्नं प्रति गच्छामः। सानत् प्रत्यययुक्तं पदमस्ति। प्रश्नः अस्ति सानच् इति पदं यद् अस्ति, सानच् इति प्रत्ययः अस्ति, सानत् प्रत्यययुक्तं पदं किम् अस्ति? चोरयानि ज्ञानम् अनन्तरं बोधमानं। सानच् इति प्रत्ययस्य अन्ते किम् आगच्छति नाम आन, पुनश्च अस्ति मान, एवं प्रकारेण पदद्वयमेव आगच्छति। अतः आनमान कुत्र अस्ति एकवारं पश्यन्तु। बोधमानम् अत्र सम्यक् अस्ति, अनन्तरं तु नास्ति, ज्ञानं तु नास्ति, नम् इति अस्ति, न इति अस्ति। ज्ञानं मध्येपि अस्ति, किन्तु ज्ञानं भवति ल्यूट् प्रत्ययान्तः। चोरयानि एतदपि किं भवति? ल्यूट् प्रत्ययान्तः अस्ति। अतः सम्यक् उत्तरम् अत्र भवति बोधमानम् इति सम्यक् उत्तरम् अत्र भवति। किञ्चित् इतोपि स्पष्टतां कुर्मः। अत्र बुद्ध प्लस् आन, बुद् प्लस् आन बोधमानम् एव, अथवा बुद् प्लस् मानं बोधमानम् इति सिद्धं भवति। अग्रिमः प्रश्नः अस्ति शिष्यः इत्यस्मिन् पदे प्रत्ययः अस्ति। शिष्यः एकः पदम् अस्ति, तत्र कः प्रत्ययः भवति? अत्र चत्वारः विकल्पाः सन्ति। शिष्यः इत्यस्मिन् पदे प्रत्ययः भवति यत्, क्षम्यताम् एकं, यत्, ल्यप्, ण्यत्, क्यप् एतेषां सर्वेषाम् अन्ते इयकार एव आगच्छति। ल्यप् तु न भविष्यति, यतोहि ल्यप् इति किं भवति? उपसर्गात् पूर्वम् आगच्छति, अतः ल्यप् प्रत्ययः तु न भवति। अतः सम्यक् उत्तरं किम् अस्ति? अत्र ऑप्शन डी एव अत्र सम्यक् उत्तरं भवति। ऑप्शन डी भवति क्यप् प्रत्ययान्तः। पूर्वमेव एतस्मिन् विषये अहम् उक्तवान् एव। क्यप् प्रत्ययः कुत्र भवति, ल्यप् प्रत्ययः पुनश्च यत् प्रत्ययः अण्यत् प्रत्ययः कुत्र भवति एतस्मिन् विषये अहं पूर्वमेव स्पष्टतामेव कृतवान्। प्रश्नसङ्ख्या 4 भवन्तः एतत् द्रष्टुम् अर्हन्ति। क्यप् प्रत्ययान्तवर्णः इत्यः, कृत्यः, अद्रुत्यः, शिष्यः, स्तुत्यः एते सर्वे क्यप् प्रत्ययान्तवर्णाः भवन्ति। तत्र सम्यक् उत्तरं भवति क्यप् इति। मूलधातुः अस्ति सास्, मूलशब्दः भवति सास् प्लस् क्यप्, शिष्यः इति सिद्धं भवति। अग्रिमः प्रश्नः अस्ति मार्ग्यः इत्यस्मिन् प्रकृतिप्रत्ययौ स्त। वर्णः अस्ति मार्ग्यः इति नास्ति, मार्गः एव भवति। अत्र प्रकृतिप्रत्ययः किं भवति? अत्र सम्यक् उत्तरं भवति ण्यत् इति। सर्वत्र ण्यप्, यत्, क्यप्, क्यप् सर्वत्र इयकार एव अन्ते आगच्छति। मृजुयुक्त ण्यत्, मृजुयुक्त ण्यत् मार्ग्यः इति सिद्धं भवति। ण्यत् इत्यतः इयकार आगच्छति, अनन्तरम् उभयोः मेलनेन एव मार्ज्यः इति शब्दं सिद्धं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। आहारः, अत्र सम्यक् उत्तरं किं भवति? इत्यस्मिन् पदे प्रकृतिप्रत्ययौ स्त। अत्र 4 विकल्पाः सन्ति। आङ्गयुक्त, ह्रायुक्त अण्, अङ्गुयुक्त, घययुक्त, आङ्गयुक्त, घय, अत्र आङ् इति भवति। अङ्ग इति हायुक्त ता, आङ्गयुक्त हायुक्त ल्यप्। अत्र ल्यप् प्रत्ययः तु न भविष्यति, यतोहि ल्यप् प्रत्ययस्य अन्ते यकार आगच्छति। त प्रत्ययः अपि न भवति, यतोहि त प्रत्ययस्य अन्ते त आगच्छति, अत्र त अपि नास्ति। अतः अण अथवा घय मध्ये एकः भवितुम् अर्हति। अत्र सम्यक् उत्तरं भवति घय प्रत्ययः इति। धातुः परमेव अस्ति, घय प्रत्ययः एव भवति। अत्र सम्यक् उत्तरं क्षणमेकं, घय प्रत्ययः अत्र सम्यक् भवति। घय प्रत्ययान्तपदाः ये भवन्ति ते पुल्लिङ्गशब्दाः एव सर्वदा भवन्ति। अतः आयुक्त, ऋयुक्त घय आहारः इति सिद्धं भवति। अग्रिमप्रश्नः अस्ति अत्यन्तः सरलः प्रश्नः। विज्ञायपदे प्रत्ययः अस्ति। विज्ञायपदे पदं प्रत्ययः भवति णिच्, ल्यप्, ण्यत्, यत्। यकारान्ते अस्ति, एकं तु निश्चितं भवति, अन्ते यकार अस्ति, अतः यत्, ण्यत्, ल्यप् एतेषु एकः भवितुम् अर्हति, णिच् तु न भवति एव। अग्रे पश्यन्तु उपसर्गः अस्ति, अतः सम्यक् उत्तरम् अत्र भवति ल्यप् इति। ल्यप् प्रत्ययः कुत्र भवति? यदि अन्ते यकार आगच्छति पुनश्च प्रारम्भिकसमये यदि उपसर्गः आगच्छति तत्र भवन्तः ल्यप् प्रत्ययः इति कर्तुम् अर्हन्ति। अत्र बि उपसर्ग प्लस् ज्ञान धातु ल्यप् प्रत्ययः एतेषां मेलनेन एव विज्ञाय इति पदं सिद्धं भवति।
अग्रिमं प्रश्नं प्रति गच्छामः। नम् तुमुन् नमितुं नमित्वा नन्तुं नमनीय। अत्र त्वा प्रत्यय तु न भवति, यतोहि अत्र त्वा इति पदस्य व्यवहारः नास्ति, त्वा प्रत्ययः नास्ति, अतः नमित्वा नास्ति। नमनीय अत्र अन्यर् प्रत्ययस्य व्यवहारम् अस्ति, एतदपि न भवति। अत्र सम्यक् उत्तरं भवति नन्तुम् इति सम्यक् उत्तरं, विकल्प सी एव अत्र सम्यक् उत्तरं भवति। यथा नम् तुमुन् नन्तुं, मकारस्य अन्ते न मध्ये एव परिवर्तनं भवति, नन्तुम् इति सिद्धं भवति। अग्रिमप्रश्नः, भूतः इति पदे प्रत्ययः अस्ति, त ताः तबतु क्यप्। सम्यक् उत्तरं ये जानन्ति वदन्तु एव कामेण्ट् बाक्स् मध्ये। भूतः इति पदे प्रत्ययः अस्ति, अत्र सम्यक् उत्तरं भवति त प्रत्यय। भूत इति पदे त प्रत्यय एव शुद्धं भवति। भूधातोः त प्रत्ययस्य योगेन एव तः भूतः इति शब्दं सिद्धं भवति। तः इति प्रत्ययः तु नास्ति एव। तबतु इति प्रत्ययस्य अन्ते आगच्छति तबत् इति आगच्छति, तथैव क्य प्रत्ययस्य अन्ते य आगच्छति, अतः सम्यक् उत्तरं भवति त इति। भू प्लस् त भूतः इति सिद्धं भवति। अन्तिमं प्रश्नं पश्यामः। विहास्य इति पदे प्रत्ययः अस्ति, त्वा क्य ल्यप् य। अत्र सम्यक् उत्तरं भवति विहस्य इति सम्यक् उत्तरं भवति, यतोहि ल्यप् प्रत्यय अन्ते अस्ति, पुनश्च अग्रे अपि उपसर्ग बि उपसर्ग अस्ति, यतः सम्यक् उत्तरं भवति ल्यप् इति। कथं भवति इत्युक्ते बि प्लस् हस् युक्त ल्यप् विहस्य इति पदं सिद्धं भवति। एते केचन अद्यतन प्रत्ययसन्दर्भात् प्रश्नाः आसन्। आशा करोमि भवन्तः अपि एतत् सर्वम् अवगतवन्तः इति। पुनः वयं मिलामः अग्रिमदिवसे, तत्र वयम् इतोपि अन्येषु विषयेषु चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि, धन्यवादः।